षोडशोऽध्यायः मोक्षसन्न्यासयोगः। अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वमिच्छाम्येत्युं त्यागस्य च ऋषिकेश पृथक् केशिशूद्रः। श्रीभगवानुवाच काम्यानां कर्मणाभ्यासं सन्न्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणा त्याज्यं पुरुषवैद्येके धर्मप्राहुर्महीयिनः यज्ञदानतपःकर्म त्यागे निश्चयं शृण्वे तत्र त्यागे भरतसत्तमः त्यागो हि पुरुषशास्त्राभिरशासंवेदितः यज्ञदानतपःकर्म त्यागं कार्यमेव यज्ञदानं तपसेवानानीषिणाम् एतान्यपि कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पात्र निश्चितं मतमुत्तमम् नियतस्य तु सन्न्यासा कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखमित्येव यत्कर्म कायते समयात्यये सङ्गद्वाराजसत्यागं नैव त्यागफलं लभेत् कार्यमित्येव यत्कर्म यतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सत्यागसात्विको मतः तद्देशाक्षरं कर्म कुशलेनांशते त्यागी सत्त्वसमाविष्टो मेधावी चिन्नसंशयः न हि देहावसाशक्यं त्यक्तुं कर्माणि शेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते अनिष्टमिष्टं मिश्रं च विविधं कर्मणः फलं भवत्यकारिणाप्येत्य न तु सन्न्यासिनां क्वचित् पञ्चैतानि महाबाहो कारणानि निबोधने साङ्ख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता करणं च पृथक्विधं विविधा च पृथक्तेषा दैवं देवात्र पञ्चमम् न्यायं वा विपरीतं वा पञ्चैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं विदः पश्यत्यकृतकृत्वा यस्य नाहं ततो भावो बुद्धिर्यस्य न लिप्यते अत्वाभिसमां लोकान् न हन्ति निवृत्तये ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्मचोदना कर्मं कर्म कर्तेति त्रिविधः कर्मसङ्ग्रहः ज्ञानं कर्म च कर्ता च त्रिदैवात्मवेदतः रोचते गुणसङ्ख्याने यथा वर्तन्तान्यपि सर्वभूतेषु येनैकं भावमव्ययीक्षते अव्यक्तं भूतेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन यज्ञानं नानाभावार्थतद्विधं येषु सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसं यच्च प्रथमवेदसंसारे सत्समहेतुकम् अतत्त्वामतदन्तं च तत्त्वामसंसाधनं नियतं सङ्गरहितं पराकार्येषकृतम् अपलापेक्षुना कर्म यत्तत्सात्विकमुच्यते यत्तु कामेक्षुना कर्म साहङ्कारेण वा पुनः क्रियते बहुलायासं तत्र यातुकार्यम् अनुबन्धं च यम्निं मानवेक्षितपौरुषम् मोहादारभ्ये कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो मनं वाली तत्युत्साहसमन्वितः सिद्धसिद्धो निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफलप्रेक्षो लुब्धो हिंसात्मको शुचिः अस्य शोकान्वितः कर्ता राजसः प्रकीर्तितः विषादेये प्रसूते च कर्ता तामसोच्यते बुद्धेर्भेदं प्रदेशेव तमस्तद्विधं रोचमानं द्वेषेण प्रकटेन नन्दया प्रवृत्तिं च निवृत्तिं च कार्यालये बन्धं मोक्षं च या वेत्ति बुद्धिः सा पार्थसात्विकी यया धर्मं च कार्यं च कार्यमेव च अयथावत्प्रजानाति बुद्धिः सा पार्थराजसी अधर्मं धर्ममिति या मन्यते तपसा वृथा सर्वकाम्यकराः बुद्धिः सा पार्थतामसी यज्ञायया धारयते मनः प्राणेन्द्रियक्रियाः योगेनाविचारिण्या बुद्धिः सा पार्थसात्विकी यया धर्मकमात्मानं तस्या धारयते अर्जुन प्रसङ्गेन फलाकाङ्क्षी बुद्धिः सा पार्थराजसी यया सप्तं भयं शोकं विषादं मदमेव च विमुह्यन्ति मेधा बुद्धिः सा पार्थसात्विकी सुखं विदधामिदं विदधं मे भरतर्षभ अभ्यासाद्
दुःखातं शमिष्यति यतदग्रे समिधा परिणामे मुखोमुखं तत्सुखं सात्विकं प्रोक्तं आत्मबुद्धिप्रसादनं परिणामे समिधा तत्सुखं राजसंस्कृतं यदग्रे चानुबन्धे च सखं मोहामत्मनः निद्रावस्य ब्रह्मलोकं तत्तामातस्तादिकं सत्वं प्रकृतिजैमुक्तं यदेवे सात्विकगुणैः ब्राह्मणाक्षत्रियाणां शूद्राणां च परन्तमा कर्माणि परिवक्तानि स्वभावप्रभवैगुणैः समोदमस्तपस्योचं शान्तिराजमवेव च ज्ञानं विज्ञानमास्तिक्यं ब्रह्मकर्मस्वभावजं शौर्यं तेजो नितार्थं युद्धे चाप्यपलायनं दानमीश्वरभावश्च चात्रं कर्मस्वभावजं वाणिज्यं वैश्य कर्मस्वभावजं परिचार्यात्मकं कर्म शूद्रस्यापि स्वभावजं शेषे कर्मणं विरता सत्येकवते नरः सकर्मनिर्धास्यतिं यथा विन्दति तच्छृणु यतप्रोक्तिभूतानां वेद सर्वं शतं स्वकर्मणा समपैश्या सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणा परमः स्वयं कर्म कुर्वन्नाप्नोति सहजं कर्म कौन्तेय सदोषमप्यन्ते सर्वारम्भा दोषेण धूमेनाग्निर्वावृताः असक्तवति सर्वत्र जितात्मा जगत्रः नैष्कर्मसिद्धिं परमां सिद्धिं प्राप्तो यथा ब्रह्मा तथा भौतिकबोधने समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्ध्या विशुद्धया युक्तो द्रव्यात्मानां नियम्य च शब्दादीनिशयान् त्यक्त्वा रागद्वेषो विदस्य च विविक्तसेवी लग्वासी यतवाक्कायमान् च ज्ञानयोगपरो नित्यं वैराग्यं समुपासितः अहङ्कारं परं सर्वं कामं क्रोधं परिग्रहं विमुच्य निर्ममशान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूतप्रसन्नात्मा न शोचति न काङ्क्षति समस्सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या मां जानाति यावन् ततो मां तत्त्वतो ज्ञात्वा विशते तदनन्तरं सर्वकर्माणि विशदः कुर्वाणो मद्व्यपाश्रयः मत्प्रसादात्माप्नोति शाश्वतं पदमव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगमपाश्रित्य मच्चित्तः भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात्मनिष्ठते यदहङ्कारमाश्रित्य मन्यते नित्यैव व्यवसायस्ते प्रकृतिस्वाम्योक्ष्यति स्वभावेन बुद्धेया निबद्धस्तेन कर्मणा कर्तुं नेच्छति यन्मोहात् करिष्यमपि तत् ईश्वरः सर्वभूतानां हृद्देशेषु न तिष्ठति भ्रामयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं स्थानं प्राप्यते शाश्वतम् इति ते ज्ञानमज्ञातं भूयात् गुरुतरं मया विमचेतेन यथेच्छसि तथा कुरु सर्वभूतमं भूयात् शृणुमे परमं वच इष्टोऽसि मे दृढमति ततो वक्ष्यामि ते कृतम् अन्नाभो तत्तो मद्यानि मां नमस्कुरु मामे वैश्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं तेन तपस्याय रामत्वाय कदाचन न चातुर्वेवाच्यं तथा मां योगयुज्यते तेन परमं मद्भक्तेषा विदाचये भक्तिं मयि परमं कृत्वा मामे वैश्यत्य संशयः तस्मात् विषयेषु कस्मिन् मे प्रियकर्तमः भवितानतमे तस्मात् अन्यप्रियतरो भुवि ज्ञानयज्ञेन तेनाहम् इष्टस्यामिति मे मतिः श्रद्धावादनसूयश्च शृणुयादपि यो नरः सोऽपि मुक्तः लोकान् प्राप्नुयात् पुण्यकर्मणाम् यच्चिदेतत् सम्पाता तये कामेण यथा यच्चिदातं मोहात् अर्जुन उवाच नष्टो मोहस्कृते लभा तत्र साधान्ययाचिता स्थितोऽस्ति गतसन्देहा कलिदेव वचनं तव
योगं योगेश्वरात् कृष्णात् साक्षात् कथयतः स्वयं राजन् संसत्य सम्पादमिदमद्भुतम् केशवार्जुनयो पुण्यं पश्यामि च मुहुर्मुहुः सत्य संसत्य लोकमद्भुतम् योगे महाराजा नृत्यानि च परक्षः यत्र योगेश्वर कृष्णात् सतनाथो धनुर्धरः तत्र श्रीयोगो श्रीकृष्णार्पणमस्तु।